श्री आञ्जनेयस्तोत्रम् शृणु देवी प्रवक्ष्यामि। स्तोत्रं सर्वाभ्यापहं सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं। तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उदयद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं। मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं। शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं। त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं। तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशब्जनयायनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम्। अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहम्। त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं। मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहम्। सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम्। एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि। स्तोत्रं सर्वाभ्यापहं सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं। तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उदयद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं। शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं। त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहम्। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं। तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशब्जनयायनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं
हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकम् द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वाभ्यापहं सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उदयत्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशजन्यायनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकम् द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वाभ्यापहं सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उदयत्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं
हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशजन्यायनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वाभ्यापहम् सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उदयत्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशजन्यायनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते
प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वाभ्यापहं सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं तप्तकाञ्चन संकाशं नानारत्नविभूषितम् उदयत्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशब्जन्यायनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वाभ्यापहं सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं तप्तकाञ्चन संकाशं नानारत्नविभूषितम् उदयत्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशब्जन्यायनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं
हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकम् द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वाभ्यापहं सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उदयत्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशजन्यायनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकम् द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वाभ्यापहं सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उदयत्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं
पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्तुतं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशब्जन्यायनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वाभ्यापहं सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उदयत्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्तुतं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशब्जन्यायनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं
भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वाभ्यापहं सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उदयद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशजन्यायनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वाभ्यापहं सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उदयद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं
पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशजन्यायनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वाभ्यापहम् सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उदयत्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशजन्यायनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वाभ्यापहम् सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितं
उदयत्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशजन्यायनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वाभ्यापहं सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उदयत्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशजन्यायनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं
पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वाभ्यापहं सर्वकामप्रदं नानां हनुमत्स्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उदयत्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं तं लक्ष्येन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पिनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडाक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरांशजन्यायनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हिरण्यवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मङ्गलं मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभायकरं धृतङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यानन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवं न संशयः।